राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं। पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्। आदौ राम तपोवनादिगमनम् हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्ण हननम् एतद्विरामायणम्।